पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं। संवेदमालिकायां पुनः सर्वेषां स्वागतम्। अहं मधुश्रीः राजाजीनगरस्य अजम्पशन् शालायां शिक्षिका अस्मि। छात्राः, इदानीं वयम् अष्टमकक्षायाः सहवासः पाठं पश्यामः। अत्र एकः श्लोकः अस्ति। जाड्यं धियो हरति सिञ्चति वाचि सत्यं मानोन्नतिं दिशति पापमपाकरोति चेतः प्रसादयति दिक्षु तनोति कीर्तिं सत्संगतिः कथय किं न करोति पुंसां। कः अर्थः? जाड्यं धियो हरति। जाड्यम् इत्युक्ते कः अर्थः? लेजिनेस्, आलस्य। धी इत्युक्ते ಬುದ್ಧಿ, ಬುದ್ಧಿಯಲ್ಲಿರ್ತಕ್ಕಂಥ ಆಲಸ್ಯವನ್ನು ಹೋಗಲಾಡಿಸ್ತದೆ. ವಾಚಿ ಸತ್ಯಂ ಸಿಂಚತಿ ವಾಚಿ ಸತ್ಯಂ. ವಾಚಿ ಇತ್ಯುಕ್ತೆ ಮಾತಿನಲ್ಲಿ, ಸತ್ಯಂ ಸಿಂಚತಿ ಸತ್ಯವನ್ನು ಸಿಂಪಡಿಸುತ್ತದೆ. ಮಾನೋನ್ನತಿಂ ದಿಶತಿ ಪಾಪಂ ಅಪಾಕರೋತಿ. ಮಾನೋನ್ನತಿಂ ನಮ್ಮ ಗೌರವವನ್ನು ಎಲ್ಲ ಕಡೆ ಹರಡುತ್ತದೆ. ಪಾಪಂ ಅಪಾಕರೋತಿ ನಮ್ಮ ಪಾಪವನ್ನು ದೂರ ಮಾಡುತ್ತೆ. ಚೇತಃ ಪ್ರಸಾದಯತಿ. ಚೇತಃ ಇತ್ಯುಕ್ತೆ ಮನಸ್ಸನ್ನು, ಪ್ರಸಾದಯತಿ ಪ್ರಸನ್ನಗೊಳಿಸುತ್ತದೆ. ದಿಕ್ಷು ತನೋತಿ ಕೀರ್ತಿಂ ದಿಕ್ಕುಗಳಲ್ಲಿಯೂ ಸಹ ನಮ್ಮ ಕೀರ್ತಿಯನ್ನು ಹರಡುತ್ತದೆ. ಯಾವುದಿದೆಲ್ಲ? ಸತ್ಸಂಗತಿ ಕಥಯ ಕಿಂ ನ ಕರೋತಿ ಪುಂಸ. ಈ ಸಜ್ಜನರ ಸಹವಾಸ ಜನರಿಗೆ ಏನು ತಾನೇ ಮಾಡೋದಿಲ್ಲ ಅಂತ ಹೇಳಿದರೆ, ಸಜ್ಜನರ ಸಹವಾಸ ಮಾಡೋದ್ರಿಂದ ಈ ಎಲ್ಲ ಲಾಭಗಳಿವೆ ಅನ್ನೋದನ್ನು ಈ ಸುಭಾಷಿತಕಾರ ಹೇಳ್ತಾ ಇದ್ದಾರೆ. ಇದಾನಿಂ ಪಶ್ಯಾಮಃ ಏಕ ಕಥಾ ಪಾಠೆ ಸಹವಾಸ ಇತಿ ಏಕ ಪಾಠೆ ಏಕ ಕಥಾ अस्ति. पश्यामः छात्राः, पश्यतु। कश्चित् चोरः अस्ति, चौर्यम् एव तस्य कार्यं। कदाचित् सः चौर्यार्थं राजभवनं प्रविशति। कश्चित् चोरः अस्ति। कश्चित् कः चित् कश्चित्. कश्चित् इत्युक्ते कः अर्थः? यावनो ಒಬ್ಬ. कश्चित् चोरः. चोरः भवन्तः जानन्ति न वा छात्राः? चोरः कಳ್ಳ अस्ति. चोरस्य कार्यं किं? चौर्यमेव तस्य कार्यं. कदाचित्. कदा कदा उत्तिष्ठन्ति छात्राः? प्रातःकाले उत्तिष्ठन्ति. कदाचित् यावागलू ಒಮ್ಮೆ. सः इत्युक्ते सः चोरः राजभवनं प्रविशति. राजभवनं पश्यतु. राजभवनं चोरः प्रविशति. तदा किं भवति? तत्र महाराज्ञी महाराजः च परस्परं वार्तालापं कुरुतः. महाराज्ञी महाराजः च परस्परं वार्तालापं. वार्तालापम् इत्युक्ते सम्भाषणं कुरुतः. कुरुतः इत्युक्ते कुर्वन्ति. करोति कुरुतः कुर्वन्ति. करोति वर्तमानकालः लट्लकार इति वदति. करोति. अत्र महाराज्ञी महाराज द्वौ स्तः, इब्बರು ಇದ್ದಾರೆ ಅಲ್ವಾ, ಆದ್ದರಿಂದ ದ್ವಿವಚನस्य ಉಪಯೋಗಂ ಕುರ್ಮः. ವಾರ್ತಾಲಾಪಂ ಕುರುತಃ. तदा राज्ञी वदति. किं वदति? महाराज भवतः पुत्री विवाहवयस्का इति स्मरति किल? भवतः पुत्री, भवतः नाम किं स्मरन्ति न वा? सम्भाषणशिबिरे भवतः ನಿಮ್ಮ ಪುತ್ರಿ ವಿವಾಹವಯಸ್ಕಃ इति स्मरति किल? स्मरणे अस्ति किल? तदा राजा वदति, प्रिये स्मरामि तत्सर्वम् अपि काले सम्भवति. किमर्थम् इदानीं त्वरा? त्वरा किमर्थम्? इदानीं नौ त्वरा किमर्थं? गड्बिडि अर्जेण्ट् याके? अत्र एकं विशेषं पश्यतु छात्राः. अत्र यत्र यत्र कृष्णवर्णमस्ति, स्मरति, स्मरामि, सम्भवति, एतत् सर्वमपि क्रियापदं भवति. क्रियापदः पाठः भवन्तः दृष्टवन्तः. क्रियापदं गच्छति, आगच्छति, चित्रसहित दृष्टवन्तः न वा छात्राः? तदेव अत्र स्मरति प्रथमपुरुष एकवचनं. स्मरामि, अहं स्मरामि. राजा वदति स्मरामि, स्मरावः, स्मरामः. अहं स्मरामि, मम स्मरणे अस्ति. तत् सर्वमपि
ಕಾಲೇ ಸಂಭವಂತಿ, ಪ್ರತಿಯೊಂದಕ್ಕೂ ಕಾಲ ಅಂತ ಬರಬೇಕು, ಕಾಲಕ್ಕೆ ಸರಿಯಾಗಿ ಎಲ್ಲ ಆಗತ್ತೆ ಇತಿ ಕಹ ವದತಿ, ರಾಜ ವದತಿ. ಕಿಮರ್ಥಂ ಇದಾನಿಂ ತ್ವರಾ, ಕಿಮರ್ಥಂ ಅರ್ಜೆಂಟ್ ಯಾಕೆ, ತ್ವರಾ ಕಿಮರ್ಥಂ, ಗಡ್ಬಿಡಿ ಕಿಮರ್ಥಂ ಇತಿ ರಾಜ ಪೃಚ್ಛತಿ. ತದಾ ರಾಜ್ಞಿ ವದತಿ, ಇದಾನಿಂ ಯುಕ್ತಃ ಕಾಲಃ ಏವ, ಇದಾನಿಂ ಯುಕ್ತಃ ಕಾಲಃ ಏವ, ತದರ್ಥಂ ಶೀಘ್ರಂ ವರಾನ್ವೇಷಣಂ ಕರೋತು. ರಾಜ, ಭದ್ರೇ ಚಿಂತಾ ಕಿಮರ್ಥಂ, आवयोः पुत्री सुंदरी अस्ति, अतः तस्याः विवाह विषये चिंता मास्तु. राज्ञी वदति, इदानीं युक्तः कालः इव, ಈಗ ಸರಿಯಾದ ಸಮಯ, ಮದುವೆ ಮಾಡಲಿಕ್ಕೆ ಸರಿಯಾದ ಸಮಯ, ಕಾಲ ಯುಕ್ತಃ ಕಾಲ ಸರಿ. ತದರ್ಥಂ ಶೀಘ್ರಂ ವರಾನ್ವೇಷಣಂ ಕರೋತು, ಶೀಘ್ರಂ ಮಂದಮನ, ಶೀಘ್ರಂ ಶೀಘ್ರಂ ವರ ಅನ್ವೇಷಣಂ, ವರಾನ್ವೇಷಣಂ. ಪಶ್ಯತು ಛಾತ್ರः, अत्र सवर्णदीर्घसन्धिः भवति, वर अकार अन्वेषणं वरान्वेषणम् आकार आगतम्, अतः सवर्णदीर्घसन्धि, सेम् वर्णः भवति न वा. करोतु, तद् वरान्वेषणं करोतु इति प्रार्थनां करोति, स्मरन्ति न वा, गच्छतु आगच्छतु करोतु इति प्रार्थनां कुर्मः, न चेत् आज्ञामपि कुर्मः. स्मरन्ति न वा छात्राः. हां, वरान्वेषणं, वर इत्युक्ते हुಡುಗನನ್ನು ಹುಡುಕೋದು, अन्वेषणं करोतु इति. राजा, भद्रे चिंता किमर्थं, आवयोः पुत्री सुंदरी अस्ति. तदा राजा वदति, भद्रे चिंता किमर्थं, किमर्थं चिंता करोति. आवयोः, आवयोः इत्युक्ते नम्मिब्बर, मम आवयोः अस्माकं, रामस्य रामयोः रामाणां भवति न वा, तथा एव मम आवयोः अस्माकं, नम्मिब्बर पुत्री सुंदरी अस्ति, बहु सुंदरी पुत्री, अतः तस्याः विवाहविषये चिंता मास्तु, चिंता मास्तु तस्याः विवाहविषये, विवाहकाले भवति इति राजा वदति. राज्ञी, किं तावत् सरला अस्ति विवाहः, तादृशाः वराः कुत्र सन्ति. नगर, राजा वदति, नगरस्य समीपे ऋष्याश्रमः अस्ति किल, तत्र योग्याः ऋषिकुमाराः निवसन्ति, ते विद्यावन्तः धीमन्तः च, तत्र गत्वा पुत्र्याः निमित्तं योग्यवरस्य अन्वेषणं करोमि. राज्ञी वदति, किं तावत् सरला अस्ति विवाह, विवाह तावत् सरल वा. इदानीं विवाह सरल अस्ति वा छात्राः, नास्ति. विवाह वरान्वेषणं पूर्वमेव चौल्ट्री बुक् कुर्वन्ति न वा, न मिलति इति विवाहार्थम्. अतः अत्र वदति, विवाह तावद् सरला नास्ति. अनन्तरं वदति, तादृशाः उत्तमवराः कुत्र सन्ति. पश्यतु छात्रा, तत्र अस्ति अस्ति, अत्र सन्ति अस्ति. सरलः अस्ति एकवचनं, वराः बहुवचनं, सन्ति, ज्ञातः वा, अस्ति सन्ति. अत्र वदति, तादृशाः वराः कुत्र सन्ति, कुत्र भवन्ति इति पृच्छति. राजा वदति, नगरस्य समीपे ऋष्याश्रमः अस्ति किल, नगरस्य समीपे अत्र ऋष्याश्रमः, तत्र योग्याः ऋषिकुमाराः निवसन्ति, तत्र योग्याः ऋषिकुमाराः निवसन्ति, ते विद्यावन्तः धीमन्तः च, ते विद्यावान्, अनन्तरं धी, धी इत्युक्ते बुद्धिवन्तः, बुद्धिमन्तः अपि भवति, बुद्धिमान्, बुद्धिमन्तः च. तत्र गत्वा पुत्र्याः निमित्तं योग्यवरस्य अन्वेषणं करोमि. पश्यतु, अत्र अस्ति, सन्ति, निवसन्ति, करोमि, एतत् सर्वं क्रियापदं. योग्यवरस्य अन्वेषणं करोमि, अहं योग्यवरस्य अन्वेषणं करोमि इति कः वदति, राजा वदति. राज्ञी, तत्र सुन्दराः वराः सन्ति वा, तत्र सुन्दराः वराः सन्ति वा, अहमपि द्रष्टुम् इच्छामि. पश्यतु, अहं यदा गच्छति मी, कदा गच्छामः. राजा, इदानीं मम राजकार्याणि सन्ति, कतिपयदिनानन्तरं गच्छामः. राज्ञी वदति, तत्र सुन्दराः वराः सन्ति वा, सुन्दराः वराः मिलन्ति वा. राज्ञी पृच्छति, पुत्र्याः वरः सुन्दरः अस्ति वा इति. तस्य कुतूहलं तस्याः. राज्ञी, अहमपि द्रष्टुम् इच्छामि, अहं यदा गच्छति मी, अहमपि द्रष्टुम् इच्छामि. कदा गच्छामः, वयं कदा गच्छामः, गच्छानि, गच्छाव, गच्छामः. राजा, इदानीं मम राजकार्याणि सन्ति, कार्याणि बहुवचनम्, अतः सन्ति. इदानीं नौ, ಈಗ मम
राजकार्याणि सन्ति मम मम अर्थः जानाति न वा मम नाम स्मरन्ति न वा मम राजकार्याणि सन्ति कतिपयदिनानन्तरं गच्छामः कति दिनानन्तरं कतिपय ಕೆಲವೊಂದು ದಿನಗಳ ನಂತರ गच्छामः इति वदति इदानीं चोरः राजभवनं प्रविशति भवन्तः जानन्ति स्मरन्ति न वा चोरः एतत् सर्वं शृणोति सः चिन्तयति अहम् इदानीं चौर्यं न करोमि ऋष्याश्रमं गच्छामि ऋषिकुमारः इव आचरामि राजा तत्र आगच्छति मां पश्यति चोरः चिन्तयति पश्यतु एतत् सर्वं शृणोति शृणोति इत्युक्ते अर्थः जानाति न वा केಳಿಸ್ಕೊಳ್ಳೋದು शृणोति श्रवण एतत् शृणोति सः चिन्तयति अहम् इदानीं चौर्यं न करोमि अहम् इदानीम् ಈಗ चौर्यं न करोमि अहं न करोमि ऋष्याश्रमं गच्छामि कुत्र गच्छामि ऋषि आश्रमं गच्छामि ऋषिकुमार इव आचरामि अहं ऋषिकुमार इव आचरामि अहं ऋषिकुमारः भवामि राजा तत्र आगच्छति अत्र न राजा तत्र कुत्र ऋष्याश्रमम् आगच्छति मां पश्यति राजा तत्र आगच्छति माम् अहम् आवां वयं मां नन्नन्नु पश्यति इति चोरः चिन्तयति मम पुत्र्याः एषः एव वरः भवतु इति अङ्गीकरोति राजा किं करोति मम पुत्र्याः एष एव वरः भवतु इति अङ्गीकरोति भविष्यं को वा जानाति इदानीं चौर्येण किञ्चित् धनं प्राप्नोमि राजपुत्र्याः पतिः भवामि चेत् समग्रं राज्यमेव प्राप्नोमि इति इदानीं राजा मम पुत्र्याः चोरः चिन्तयति पश्यतु चोरः कथं चिन्तयति मम पुत्र्याः एषः एव वरः भवतु एषः सः न एषः स्मरन्ति न वा एषः एव वरः भवति एव शब्दस्य अर्थः सत्यम् एव वदामि सत्यमेव जयते एव अर्थः ज्ञातः वा सत्यम् एव वदामि सत्यमेव जयते एषः एव वरः भवतु इति अङ्गीकरोति नन्नನ್ನು ಒಪ್ಕೋತಾರೆ भविष्यं को वा जानाति भविष्यं कः जानाति इदानीं चौर्येण किञ्चित् धनं प्राप्नोमि इदानीं चौर्यं करोमि चेत् किञ्चित् धनं प्राप्नोमि राजपुत्र्याः पतिः भवामि चेत् समग्रं राज्यमेव प्राप्नोमि इति राजपुत्र्याः भवामि चेत् राजानन्तरं मम एव राज्यं समग्रं राज्यं प्राप्नोमि पठितेने इति कः चिन्तयति चोरः चिन्तयति पश्यतु कथं चोरः चिन्तयन् अस्ति हसति न वा सन्तोषः चोरस्य चोरः कुत्र गच्छति ऋष्याश्रमं गच्छति ऋषिकुमार इव व्यवहरति प्रतिदिनं प्रातःकाले शीघ्रम् उत्तिष्ठति नदीजलेन स्नानं करोति चोरः कुत्र गच्छति ऋष्याश्रमं गच्छति ऋषिकुमारः इव व्यवहरति इव हागे पुत्री माता इव अस्ति वदति न वा ऋषिकुमारः इव सः ऋषिकुमारः वा न सः चोरः परन्तु ऋषिकुमारः इव व्यवहरति माता इव पुत्री तथा लता मंगेशकर इव गायति तथा वदति न वा हागे ऋषिकुमार इव व्यवहारं करोति कः व्यवहारं करोति चोरः व्यवहारं करोति तत्र पश्यतु तत्र चोरः अपि अस्ति ऋषिकुमारः एव व्यवहारं करोति प्रतिदिनं प्रातःकाले शीघ्रम् उत्तिष्ठति निद्रां करोति शीघ्रम् उत्तिष्ठति नदीजलेन स्नानं करोति नदीजलेन नाम शैत्यजलेन सह स्नानं करोति शीघ्रम् उत्तिष्ठति ब्राह्मीमुहूर्ते उत्तिष्ठति वेदाध्ययनं करोति देवध्यानं करोति सर्वदा देवध्यानं करोति पूजाम् अध्ययनं योगाभ्यासं च करोति परिणामात् चोरस्य मनः ऋषिजीवने आसक्तं सर्वदा सः किं करोति चोरः देवध्यानं करोति पूजाम् अध्ययनम् इत्युक्ते पठनम् अध्ययनम् इत्युक्ते पठनं करोति किं पठति वेदं सर्वं पठति अभ्यासं करोति तस्य मनः इदानीम् अध्ययने आसक्तः योगाभ्यासं करोति पठनं करोति अध्ययनं च करोति ಮಾಡುತ್ತಾನೆ ಪರಿಣಾಮ किम् अभवत्
चोरस्य मनः ऋषिजीवने असक्तम् इदानीं चोरः ऋषिजीवने असक्तः प्रातःकाले शीघ्रम् उत्तिष्ठति स्नानं करोति एवं ऋषिजीवनं बहु इच्छति इदानीं चोरः 15 दिनानाम् अनन्तरं राजा ऋष्याश्रमं गच्छति सर्वान् अपि ऋषिकुमारान् परिशीलयति चोरं पश्यति 15 दिनानाम् अनन्तरं 15 जानन्ति संख्या 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 15 ದಿನಾನಾಂ ಅನಂತರಂ 15 ದಿನದ ನಂತರ ರಾಜ ಋಷ್ಯಾಶ್ರಮಂ ಗಚ್ಚತಿ ಇದಾನಿಂ 15 ದಿನಾನಾಂ ರಾಜಕಾರ್ಯಾಣಿ ಸಮಾಪ್ತಂ ಋಷ್ಯಾಶ್ರಮಂ ಗಚ್ಚತಿ ಸರ್ವಾನ್ ಋಷಿಕುಮಾರಾನ್ ಪರಿಶೀಲಯತಿ ಸರ್ವೇ ಉಪವಿಶಂತಿ ಸರ್ವಾನ್ ಋಷಿಕುಮಾರಾನ್ ಪರಿಶೀಲಯತಿ ಚೋರಂ ಪಶ್ಯತಿ ರಾಜ ಚೋರಂ ಪಶ್ಯತಿ ಚಿಂತಯತಿ ರಾಜ ಓ ಏಷ ಏವ ವರಃ ಭವತು इति मनसा निर्णयं करोति एष एव वरः भवतु इति राजा मनसि निर्णयं करोति सः चोरसमीपं गत्वा प्रार्थयति आर्य कृपया भवान् मम पुत्र्याः पाणिग्रहणं करोतु इति एषः एव सः न एषः एव एष इत्युक्ते एषः चोर एव वरः भवतु मधुमग वरः भवतु ನನ್ನ ಮಗಳಿಗೆ भवतु भवतु स्मरन्ति भवतु भवति अत्र भवतु इति मनसा निर्णयं करोति डिसिशन् स्वीकरोति कः राजा चोरसमीपं गत्वा चोरसमीपं गच्छति राजा प्रार्थनां करोति प्रार्थयति आर्य कृपया भवान् मम पुत्र्याः पाणिग्रहणं करोतु मम पुत्र्याः पाणि इत्युक्ते कः अर्थः हस्तं ग्रहणं मम पुत्र्याः पाणि इत्युक्ते हस्त ग्रहणम् इत्युक्ते ग्रहणं हिडियोदु पाणिग्रहणं करोतु इत्युक्ते कः अर्थः विवाहं करोतु इति कः वदति राजा चोरं वदति तदानीं चोरः किं वदति पूर्वम् एतदर्थम् एव मया प्रयत्नः कृतः किन्तु अत्र आश्रमे ऋषिकुमाराणां सहवासेन अहं विवेकं प्राप्तवान् अतः इदानीम् अहं भोगं न इच्छामि इति वदति तदानीम् इदानीं न तदानीं चोरः वदति पूर्वम् एतदर्थम् एव मया प्रयत्नः कृतः ಮೊದಲು ಇದಕ್ಕೋಸ್ಕರ ನಾನು ಪ್ರಯತ್ನ ಮಾಡಿದ್ದೆ ಅಳಿಯ ಆಗಬೇಕು ಅಂತ ಪ್ರಯತ್ನ ಮಾಡಿದೆ किन्तु अत्र आश्रमे ऋषिकुमाराणां सहवासेन ऋषिकुमारस्य कुमारयोः कुमाराणां षष्ठीविभक्ति बहुवचनं किन्तु अत्र आश्रमे रामे सप्तमी विभक्ति आश्रमदल्लि आश्रमे ऋषिकुमाराणां सहवासेन अहं विवेकं प्राप्तवान् किं प्राप्तवान् बुद्धि विवेकं प्राप्तवान् अतः इदानीम् अहं भोगं न इच्छामि इदानीम् अहं भोगं न इच्छामि अहं सन्यासीजीवनमेव इच्छामि ऋषिजीवनमेव इच्छामि इति कः वदति चोरः वदति पश्यतु चोरस्य मनः परिवर्तनम् अभवत् चोरः इदानीं ऋषिकुमाराणां सहवासेन सः अपि ऋषिकुमारः भवितुम् इच्छति अतः वदति इदानीम् अहं भोगम् इच्छामि राजा धन कनकं किमपि न इच्छामि ऋषिकुमारस्य जीवनं करोमि इति सा वदति अतः एवं सज्जनसहवासेन चोरः अपि ऋषिकुमार इव निस्पृहः संवृत्तः अतः एवं सज्जनसहवासेन सज्जनर सहवासदिंद चोरः अपि ऋषिकुमार इव निस्पृह संवृत चोरनु कूड ऋषिकुमारनंते निस्वार्थनादनु अतः वदति छात्राः गुणवज्जन संसर्गाद्याति स्वल्पोपि गौरवं पुष्पमालानुषंगेन सूत्रं शिरसि धार्यते कियत् सुन्दरः श्लोकः पश्यतु सुभाषितं कियत् सुन्दरमस्ति गुणवज्जन संसर्गात् याति स्वल्पोपि गौरवं गुणवज्जन सज्जनर सहवासदिंद स्वल्पोपि गौरवं याति सज्जनर सहवास ಮಾಡೋದ್ರಿಂದ ನಾವು ಸಹ ಗೌರವವನ್ನು ಪಡಿತೇವೆ ಹೇಗೆ ಪುಷ್ಪಮಾಲಾನುಷಂಗೇನ ಸೂತ್ರಂ ಶಿರಸಿ ಧಾರ್ಯತೆ ಯಾರಾದರೂ ದೇವರಿಗೆ ಬರೀ ಸೂತ್ರ ಅಂದರೆ ದಾರವನ್ನು ದೇವರಿಗೆ ಅರ್ಪಿಸುವುದಿಲ್ಲ ಅಥವಾ ದಾರ ತಗೊಂಡು ತಲೆಯಲ್ಲಿ ಮುಡ್ಕೊಳ್ತಾರಾ ಇಲ್ಲ ಆದರೆ ಹೂವಿನ ಜೊತೆಗೆ
ದಾರವೂ ಕೂಡ ನಾವು ತಲೆಯಲ್ಲಿ ಏರಿಸ್ತೇವೆ, ದೇವ್ರಿಗೆ ಹಾಕ್ತೀವಲ್ಲ, ದೇವ್ರಿಗೆ ಬರೀ ಹಾರ ಹಾಕಲ್ಲ, ಪುಷ್ಪದ ಜೊತೆಗೆ ಆ ದಾರ ಹಾಕ್ತೀವಿ. ಈ ರೀತಿಯಲ್ಲಿ ಪುಷ್ಪಮಾಲಾನುಷಂಗೇನ, ಪುಷ್ಪಮಾಲೆಯ ಜೊತೆಗೆ ಸೂತ್ರಂ, ದಾರವೂ ಕೂಡ ಶಿರಸಿ ಧಾರ್ಯತೆ, ತಲೆಯಲ್ಲಿ ಮುಡಿತಾರೆ, ದೇವರ ಮುಡಿಗೆ ಏರಿಸ್ತೇವೆ ಅಲ್ವಾ, ದೇವರ ಮುಡಿಗೆ ಬರೀ ದಾರ ಹಾಕಲ್ಲ, ಹೂವಿನ ಜೊತೆಗೆ ದಾರವೂ ಕೂಡ ದೇವರ ಮುಡಿಯನ್ನು ಏರಲ್ಪಡ್ತದೆ. ಅತಃ ವದತಿ, ಅಲ್ಲಿ ದಾರಕ್ಕೂ ಸಹ ಒಂದು ಇಂಪಾರ್ಟೆನ್ಸ್ ಬಂತು, ದಾರಕ್ಕೂ ಮಹತ್ವ ಬಂತು, ದಾರದ ಜೀವನವೂ ಸಾರ್ಥಕವಾಯಿತು. ಹೇಗೆ? ಪುಷ್ಪಮಾಲೆ, ಪುಷ್ಪದ ಜೊತೆಗೆ ಹೂವಿನ ಜೊತೆಗೆ ದಾರವೂ ಕೂಡ ಸ್ವರ್ಗಕ್ಕೆ ಹೋಯಿತು ಅನ್ನೋ ಮಾತನ್ನು ನೀವು ಕೇಳಿದ್ದೀರಲ್ವ ಛಾತ್ರಾಃ. ತಥೈವ ಅತ್ರ ವದತಿ ಪುಷ್ಪಮಾಲಾನುಷಂಗೇನ ಸೂತ್ರಂ ಶಿರಸಿ ಧಾರ್ಯತೆ, ಪುಷ್ಪಮಾಲೆಯ ಜೊತೆಗೆ ದಾರವನ್ನು ಕೂಡ ನಾವು ಶಿರಸಿ ಧಾರ್ಯತೆ, ತಲೆಯಲ್ಲಿ ಇಟ್ಕೋತೇವೆ, ದೇವರಿಗೆ ಅರ್ಪಿಸ್ತೇವೆ. ಅತಃ ವದತಿ ಗುಣವಜ್ಜನ ಸಂಸರ್ಗಾತ್ ಯಾತಿ ಸ್ವಲ್ಪೋಪಿ ಗೌರವಂ, ಸಜ್ಜನರ ಸಹವಾಸ ಮಾಡೋದ್ರಿಂದ ನಾವು ಗೌರವವನ್ನು ಪಡಿತೇವೆ. ಯಾವ ರೀತಿಯಲ್ಲಿ, ಯಾವುದಕ್ಕೆ ಹೋಲಿಸಿದ್ದಾರೆ, ಯಾವ ರೀತಿಯಲ್ಲಿ ಪುಷ್ಪಮಾಲೆಯ ಜೊತೆಗೆ ದಾರವೂ ಕೂಡ ದೇವರ ಮುಡಿಗೆ ಏರು ಹಾಗೆ ಸಜ್ಜನರ ಸಹವಾಸದಿಂದ ನಾವು ಕೂಡ ಗೌರವವನ್ನು ಪಡಿತೇವೆ ಎನ್ನುವ ವಿಚಾರ ಸಹವಾಸ ಪಾಠೇನ ವಯಂ ಜ್ಞಾತವಂತಹ. ಕಥಾ ಸಮ್ಯಕ್ ಅಸ್ತಿ ನವ ಛಾತ್ರಾಃ, ಸಮ್ಯಕ್ ಅವಗಂತಃ ನವ? ಅಸ್ತು, ಇದಾನಿಂ ವಯಂ ಪ್ರಶ್ನೋತ್ತರಂ ಪಶ್ಯಾಮಃ ವಾ? ಪುನಃ ಅರ್ಥಃ ವಕ್ತವ್ಯಂ ಮಾಸ್ತು, ಸಮ್ಯಕ್ ಅರ್ಥಃ ಅಭವತ್ ಛಾತ್ರಾಃ. ಅಸ್ತು, ಅಗ್ರೆ ಗಚ್ಚಾಮಃ. ಏಕವಾಕ್ಯೇನ ಉತ್ತರಂ ಲಿಖತ. ಚೋರಃ ಚೌರ್ಯಾರ್ಥಂ ಕುತ್ರ ಪ್ರವಿಶತಿ? ಋಷ್ಯಾಶ್ರಮೇ ಕಃ ಋಷಿಕುಮಾರಃ ಇವ ಆಚರತಿ? ಉತ್ತರಂ ಕಿಂ? ಚೋರಃ ಚೌರ್ಯಾರ್ಥಂ ಕುತ್ರ ಪ್ರವಿಶತಿ? ಚೋರಃ ಚೌರ್ಯಾರ್ಥಂ ರಾಜಭವನಂ ಪ್ರವಿಶತಿ. ಉತ್ತಮಂ ಭವಂತ ಜಾನಂತಿ, ಚೋರಃ ರಾಜಭವನಂ ಪ್ರವೇಶಂ ಕರೋತಿ ನವ? ಋಷ್ಯಾಶ್ರಮೇ ಕಃ ಋಷಿಕುಮಾರ ಇವ ಆಚರತಿ? ಋಷ್ಯಾಶ್ರಮೇ ಚೋರಃ ಋಷಿಕುಮಾರ ಇವ ಆಚರತಿ. ಅಗ್ರೆ ಪಶ್ಯಾಮಃ ಛಾತ್ರಾಃ. ರಾಜ ಕಾನ್ ಪರಿಶೀಲಯತಿ? ಚೋರಃ ಋಷಿಕುಮಾರಾಣಾಂ ಸಹವಾಸೇನ ಕಿಂ ಪ್ರಾಪ್ತವಾನ್? ರಾಜ ಕಾನ್ ಪರಿಶೀಲಯತಿ? ಚಿಂತಯತು ಛಾತ್ರಾಃ. ರಾಜ ಕಾನ್ ಪರಿಶೀಲಯತಿ? ರಾಜ ಸರ್ವಾನ್ ಋಷಿಕುಮಾರಾನ್ ಪರಿಶೀಲಯತಿ. ಋಷಿಕುಮಾರಾನ್. ಚೋರಃ ಋಷಿಕುಮಾರಾಣಾಂ ಸಹವಾಸೇನ ಕಿಂ ಪ್ರಾಪ್ತವಾನ್? ಋಷಿಕುಮಾರಾಣಾಂ ಸಹವಾಸೇನ ವಿವೇಕಂ ಪ್ರಾಪ್ತವಾನ್. ನಾವ ಉತ್ತಮ ವಿವೇಕಂ ಏಷ ಪ್ರಾಪ್ತವಾನ್. ಲಿಖಂತು ಪಠಂತು ಅಗ್ರೆ ಗಚ್ಚಾಮಿ. ಇದಾನಿ ರಿಕ್ತಸ್ಥಾನಾನಿ ಪಶ್ಯತು. ಪುತ್ರ್ಯಾಃ ನಿಮಿತ್ತಂ ಡ್ಯಾಶ್ ಅನ್ವೇಷಣಂ ಕರೋಮಿ. ದ್ವಿತೀಯಂ ಇದಾನಿ ಮಮ ಡ್ಯಾಶ್ ಕಾರ್ಯಾಣಿ ಸಂತಿ. ಮಮ ಪುತ್ರ್ಯಾಃ ಏಷಃ ಏವ ಡ್ಯಾಶ್ ಭವತು. ಅತಃ ಇದಾನಿಂ ಅಹಂ ಡ್ಯಾಶ್ ನ ಇಚ್ಛಾಮಿ. ರಿಕ್ತಸ್ಥಾನಾನಿ ಪೂರಯತು ಛಾತ್ರಾಃ. ಮಮ ಪುತ್ರ್ಯಾಃ ನಿಮಿತ್ತಂ ಅತ್ರ ಡ್ಯಾಶ್ ಅನ್ವೇಷಣಂ ಕರೋಮಿ. किं भवति? योग्यवरस्य अन्वेषणं करोमि. योग्यवरस्य अन्वेषणं करोमि. इदानीं मम डैश् कार्याणि सन्ति, राजकार्याणि सन्ति. मम पुत्र्याः एषः एव वरः भवतु. अतः इदानीम् अहं भोगं न इच्छामि. अहं ऋषिकुमारः एव भवामि, भोगं न इच्छामि. अस्तु, विरुद्धार्थकपदानि पश्यामः. अस्ति, भवन्तः वदन्तु छात्राः, अस्ति किं भवति? अस्ति नास्ति. स्मरन्ति न वा? जलम् अस्ति, जलं नास्ति. घटी अस्ति, घटी नास्ति. ततः अस्ति नास्ति. वृष्टिः अस्ति वा? मळे वृष्टिः अस्ति वा? नास्ति. वृष्टिः अस्ति, वृष्टिः नास्ति. सूर्यः नास्ति, सूर्यः अस्ति. चन्द्रः नास्ति. स्मरन्ति न वा? शीघ्रं. शीघ्रम् इत्युक्ते कथं? विरुद्धार्थकपदं शीघ्रं भोजनं करोति, शीघ्रं गच्छति. मन्दं मन्दं गच्छति, मन्दं भोजनं करोति. सरलं कठिनं. सरलम् अस्ति, कठिनम् अस्ति. संस्कृतभाषा सरला भाषा, नैव क्लिष्टा न च कठिना. संस्कृतभाषा सरला भाषा. सरलं कठिनं.
योग्य अयोग्याः योग्याः अयोग्याः। अग्रे गच्छामः। समानार्थकपदानि लिखत। अर्थं लेखनीयं। चोरः, भवनं, कालः, शीघ्रं। चोरः कः समानार्थकपदं? स्तेनः, तस्करः इति अपि वदन्ति छात्राः। स्तेनः तस्करः। भवनम्, आलयः, मन्दिरं, यत्किमपि वक्तुं शक्यते। भवनम्, आलयः। कालः समयः। शीघ्रम्, आशु, शीघ्रं शीघ्रम् आशु इति अर्थः। समानार्थकपदं ज्ञातः न वा? सर्वम् अभ्यासं कुर्वन्तु छात्राः। अग्रे गच्छामः। संयोजयत। अत्र अविभागे किं किम् अस्ति? राजभवनं, वार्तालापं, धनं, ऋषिकुमारान्। आविभागे करोति, प्रविशति, परिशीलयति, प्राप्नोति इति अस्ति। चिन्तयतु छात्राः, राजभवनं किं भवेत्? किं भवति राजभवनं? किं भवति? पश्यतु, चिन्तयतु। इदानीं भवन्तः वदन्ति उत्तरं। राजभवनं प्रविशति। कः प्रविशति राजभवनं? चोरः। वार्तालापं करोति, धनं प्राप्नोति, ऋषिकुमारान् परिशीलयति। सम्यक्। अग्रे गच्छामः। प्रश्ननिर्माणं कुरुत। अत्र रेखाङ्कितपदानि अवलम्ब्य प्रश्ननिर्माणं। रेखाङ्कित, अत्र रेखा, अत्र अण्डर्लैन् कृतं न वा? रेखाङ्कित इत्युक्ते अण्डर्लैन् कृतं। तस्य प्रश्नं वक्तव्यं भवन्तः। अत्र पश्यतु। चौर्यकरणं चोरस्य कार्यम्। आश्रमे योग्याः ऋषिकुमाराः निवसन्ति। चोरः नदीजलेन स्नानं करोति। चोरः ऋषिकुमाराणां सहवासेन विवेकं प्राप्तवान्। इदानीं प्रश्नं कुर्वन्तु छात्राः। चौर्यकरणं चोरस्य कार्यं। पश्यतु, चोरस्य षष्ठीविभक्ति। कः कौकेकं कौकान् स्मरन्ति न वा? कथं भवति वदतु, पश्यामः एकवारं। चौर्यकरणं कस्य कार्यम्? उत्तमम्, उत्तमः छात्राः। कस्य कार्यं? चौर्यकरणं चोरस्य कार्यम्। उत्तमम्। इदानीं वदन्तु। आश्रमे योग्याः ऋषिकुमाराः निवसन्ति। ऋषिकुमाराः बहुवचनं दृश्यते न वा? हाँ, कथं प्रश्नः? कः कौके कं कौकान् न वा? अत्र आश्रमे योग्याः ऋषिकुमाराः स्थाने किं लिखन्ति? के। कः कौके निवसन्ति? ऋषिकुमाराः निवसन्ति। चोरः नदीजलेन स्नानं करोति। स्नानं कथं प्रश्नं कर्तुं शक्यते? चोरः नदीजलेन किं करोति? चोरः नदीजलेन स्नानं करोति। उत्तमं। चोरः ऋषिकुमाराणां सहवासेन विवेकं प्राप्तवान्। अत्र ऋषिकुमाराणां, रामाणां, रामस्य रामयोः रामाणां स्मरन्ति न वा? अत्र कथं प्रश्नः? चोरः ऋषिकुमाराणां नास्ति। किं लेखनीयं? केषां, कस्य, कयोः, केषां, केषां सहवासेन विवेकं प्राप्तवान्। केषां सहवासेन? ज्ञातः न वा छात्राः? उत्तमम्। इदानीं वाक्यशुद्धिं कुरुत। वाक्यं शुद्धं करणीयम्। अत्र दोषाः सन्ति, शुद्धं कुर्मः वा? अस्तु। चोरः चौर्यार्थं राजभवनं प्रविशति। तादृशाः वरः कुत्र सन्ति? अहम् अपि द्रष्टुम् इच्छति। महाराजः सर्वान् अपि ऋषिकुमारः परिशीलयति। वाक्यशुद्धिं कुरुत छात्राः। चोरः चौर्यार्थं राजभवनं प्रविशन्ति। अत्र चोरः अस्ति, प्रविशन्ति भवति वा? भवति वा? न भवति न वा? अत्र चोरः एकवचने अस्ति, अतः क्रियापदम् एकवचने एव भवितव्यं। प्रविशति। चोरः चौर्यार्थं राजभवनं प्रविशति। उत्तमं। तादृशाः वरः कुत्र सन्ति? पश्यतु, तादृशाः बहुवचनं, सन्ति बहुवचनं, वरः। अत्र शुद्धिं कुर्मः। किं भवितव्यं? तादृशाः वराः। वराः कुत्र सन्ति? वरा सन्ति अस्ति, अतः वराः। अहमपि द्रष्टुम्
इच्छति अहं यदा गच्छति किं भवितव्यं भवन्तः जानन्ति एव छात्राः वदन्तु अहमपि द्रष्टुम् इच्छामि सत्यं यदा अहम् आगच्छति मी उक्तं न वा अहं गच्छामि अहं पठामि अहम् इच्छामि महाराजः सर्वान् अपि ऋषिकुमारः परिशीलयति महाराजः सर्वान् अपि किं भवितव्यं ऋषिकुमारः सम्यक् वा सर्वान् ऋषिकुमारान् रामशब्दं स्मरन्तु छात्राः रामः रामो रामाः रामं रामो रामान् ऋषिकुमारान् परिशीलयति अस्तु अतः वयं समापयामः धन्यवादः छात्रः शुभं भूयात्।